श्री हनुमद्रक्षा स्तोत्रम्। वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधास्य करमर्दनम् उद्यदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे। वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधास्य करमर्दनम् उद्यदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे। वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधास्य करमर्दनम् उद्यदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे। वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधास्य करमर्दनम् उद्यदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे। वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम्
अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधाशि करमर्दनम् उज्जदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधाशि करमर्दनम् उज्जदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधाशि करमर्दनम् उज्जदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधाशि करमर्दनम् उज्जदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यसङ्कास मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दधाशि करमर्दनम् उज्जदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं
दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दधाशि करमर्दनम् उद्यदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यसङ्कास मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दधाशि करमर्दनम् उद्यदीषणकोदण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे इति श्री हनुमद्रक्षास्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।